साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। इमान्ते धियं प्रभारे महामहिमस्य स्तोत्रधिजनायत्ता आनजे तमुत्सवे च प्रसवे च सा सहिमिन्द्रन् देवासश्यवासामदन्ननु अस्य श्रवो नद्यः सप्त बिभ्रदिद्या वा क्षामा पृथिवीदर्शतं वपुः अस्मे सूर्या चन्द्रमसाभिचक्षे श्रद्धेतमिन्द्रशरतो वितर्तुरम् तं स्मारथम् अघवन् प्रावासातये दैत्रय्यन्ते अनुमदामसङ्गमे आजाना इन्द्रमनासा पुरुष्टुतत्त्वा यद्भ्यो मघवन् शर्मा यच्छनः वयम् जाये मत्वया युजावृतमस्माकमंशमुदा वा भरे भरे अस्मभ्यामिन्द्रवरेवः सुगङ्ग्रेधि प्रशत्रूणाम् मघवन् वृष्ण्यारुच नानाहित्वा हवामाना जना इमे धनानान्धर्तरवासा विपन्यवाः अस्माकम् स्मारथमादिष्ठसादये दैत्रम् हीन्द्रनिभृतम् मनस्तव बोधिता बाहू अमितक्रतुः सिंहः